ॐ नमो भगवते वासुदेवाय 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 धृतराष्ट्र उवाच धृतराष्ट्र उवाच धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे धर्मक्षेत्रे कुरुक्षेत्रे धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः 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 मामकाः पाण्डवाश्चैव मामकाः पाण्डवाश्चैव मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय किमकुर्वत सञ्जय किमकुर्वत सञ्जय सञ्जय उवाच सञ्जय उवाच सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकम् दृष्ट्वा तु पाण्डवानीकम् दृष्ट्वा तु पाण्डवानीकम् व्यूढं दुर्योधनस्तदा व्यूढं दुर्योधनस्तदा व्यूढं दुर्योधनस्तदा आचार्यम् उपसङ्गम्य आचार्यम् उपसङ्गम्य आचार्यमुपसङ्गम्य राजा वचनमब्रवीत् राजा वचनमब्रवीत् राजा वचनमब्रवीत् पश्यैतां पाण्डुपुत्राणां पश्यैतां पाण्डुपुत्राणां पश्यैतां पाण्डुपुत्राणां आचार्य महतीं च मोम् आचार्य महतीं च मोम् आचार्य महतीं च मोम् व्यूढां द्रुपदपुत्रेण व्यूढां द्रुपदपुत्रेण व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमता तव शिष्येण धीमता तव शिष्येण धीमता अपर्याप्तं तदस्माकम् अपर्याप्तं तदस्माकम् अपर्याप्तं तदस्माकम् बलं भीष्माभिरक्षितं बलं भीष्माभिरक्षितं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषां पर्याप्तं त्विदमेतेषां पर्याप्तम् इदमेतेषाम् बलम् भीमाभिरक्षितम् बलम् भीमाभिरक्षितम् बलम् भीमाभिरक्षितम् तस्य सञ्जनयन् हर्षम् तस्य सञ्जनयन् हर्षम् तस्य सञ्जनयन् हर्षम् कुरु वृद्धा पितामहः कुरु वृद्धा पितामहः कुरु वृद्धा पितामहः सिंहनादम् विनद्योच्चैः सिंहनादम् विनद्योच्चैः सिंहनादं विनद्योच्चैः शङ्खं दद्मौ प्रतापवान् शङ्खं दद्मौ प्रतापवान् शङ्खं दद्मौ प्रतापवान् ततः श्वेतैर्हयैर्युक्ते ततः श्वेतैर्हयैर्युक्ते ततः श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ महति स्यन्दने स्थितौ महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव माधवः पाण्डवश्चैव माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदद्मतुः दिव्यौ शङ्खौ प्रदद्मतुः दिव्यौ शङ्खौ प्रदद्मतुः पाञ्चजन्यम् ऋषिकेशो पाञ्चजन्यम् ऋषिकेशो पाञ्चजन्यम् ऋषिकेशो देवदत्तम् धनञ्जयः देवदत्तम् धनञ्जयः देवदत्तम् धनञ्जयः पौण्ड्रम् दद्मौ महाशङ्खम् पौण्ड्रम् दद्मौ महाशङ्खम् पौण्ड्रम् दद्मौ महाशङ्खम् भीमकर्मा वृकोदरः भीमकर्मा वृकोदरः भीमकर्मा वृकोदरः अनन्तविजयम् राजा अनन्तविजयम् राजा अनन्तविजयम् राजा कुन्तीपुत्रो युधिष्ठिरः कुन्तीपुत्रो युधिष्ठिरः कुन्तीपुत्रो युधिष्ठिरः नकुलः सह देवश्च नकुलः सह देवश्च नकुलः सह देवश्च सुघोषमणिपुष्पकौ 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 सघोषोधार्तराष्ट्राणाम् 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 हृदयानि व्यधारयत् हृदयानि व्यधारयत् हृदयानि व्यधारयत् नभश्च पृथिवीम् चैव नभश्च पृथिवीम् चैव नभश्च पृथिवीम् चैव तुमलो अभ्यनुनादयन् तुमलो अभ्यनुनादयन् तुमलो अभ्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा अथ व्यवस्थितान् दृष्ट्वा अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः धार्तराष्ट्रान् कपिध्वजः धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसंपाते प्रवृत्ते शस्त्रसंपाते प्रवृत्ते शस्त्रसंपाते धनुरुद्यम्य पाण्डवः धनुरुद्यम्य पाण्डवः
तदनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् ऋषिकेशं तदा वाक्यम् ऋषिकेशं तदा वाक्यम् इदमाहामहीपते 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 अर्जुन उवाच अर्जुन उवाच अर्जुन उवाच सेनयोरुभयोर्मध्ये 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 रथं स्थापय मे अच्युत रथं स्थापय मे अच्युत रथं स्थापय मे अच्युत यावदेता निरीक्षेहम् यावदेता निरीक्षेहम् यावदेता निरीक्षेहम् योद्धुकामानवस्थितान् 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 कैर्मया सह योद्धव्यम् कैर्मया सह योद्धव्यम् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे अस्मिन् रणसमुद्यमे अस्मिन् रणसमुद्यमे योत्स्यमानानवेक्षेहम् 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 ययेतेऽत्र समागताः ययेतेऽत्र समागताः ययेतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धे धार्तराष्ट्रस्य दुर्बुद्धे धार्तराष्ट्रस्य दुर्बुद्धे युद्धे प्रियचिकीर्षवः युद्धे प्रियचिकीर्षवः युद्धे प्रियचिकीर्षवः सञ्जय उवाच सञ्जय उवाच सञ्जय उवाच एवमुक्तो ऋषिकेशो एवमुक्तो ऋषिकेशो एवमुक्तो ऋषिकेशो गुडाकेशेन भारत गुडाकेशेन भारत गुडाकेशेन भारत सेनयोरुभयोर्मध्ये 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 स्थापयित्वा रथोत्तमम् स्थापयित्वा रथोत्तमम् स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः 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 सर्वेषां च महीक्षिताम् सर्वेषां च महीक्षिताम् सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् उवाच पार्थ पश्यैतान् उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति समवेतान् कुरूनिति समवेतान् कुरूनिति तान् समीक्ष्य स कौन्तेयः तान् समीक्ष्य स कौन्तेयः तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् सर्वान् बन्धूनवस्थितान् सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टो कृपया परयाविष्टो कृपया परयाविष्टो विषीदन्निदमब्रवीत् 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 अर्जुन उवाच अर्जुन उवाच अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण दृष्ट्वेमं स्वजनं कृष्ण दृष्ट्वेमं स्वजनं कृष्ण युयुत्सं समुपस्थितम् युयुत्सं समुपस्थितम् युयुत्सं समुपस्थितम् सीदन्ति मम गात्राणि सीदन्ति मम गात्राणि सीदन्ति मम गात्राणि मुखं च परिशुष्यति मुखं च परिशुष्यति मुखं च परिशुष्यति वेपतुश्च शरीरे मे वेपतुश्च शरीरे मे वेपतुश्च शरीरे मे रोमहर्षश्च जायते रोमहर्षश्च जायते रोमहर्षश्च जायते गाण्डीवं स्रंसते हस्तात् गाण्डीवं स्रंसते हस्तात् गाण्डीवं स्रंसते हस्तात् त्वच्चैव परिदह्यते त्वच्चैव परिदह्यते त्वच्चैव परिदह्यते न च शक्नोम्यवस्थातुम् न च शक्नोम्यवस्थातुम् न च शक्नोम्यवस्थातुम् भ्रमतीव च मे मनः भ्रमतीव च मे मनः भ्रमतीव च मे मनः निमित्तानि च पश्यामि निमित्तानि च पश्यामि निमित्तानि च पश्यामि विपरीतानि केशव विपरीतानि केशव विपरीतानि केशव न च श्रेयोऽनुपश्यामि न च श्रेयोऽनुपश्यामि न च श्रेयोऽनुपश्यामि हत्वा स्वजनमाहवे हत्वा स्वजनमाहवे हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न काङ्क्षे विजयं कृष्ण न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च न च राज्यं सुखानि च न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं नो राज्येन गोविन्द किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा किं भोगैर्जीवितेन वा किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितं नो येषामर्थे काङ्क्षितं नो येषामर्थे काङ्क्षितं नो राज्यं भोगाः सुखानि च राज्यं भोगाः सुखानि च राज्यं भोगा सुखानि च तैमे अवस्थिता युद्धे तैमे अवस्थिता युद्धे
तैमेव स्थिता युद्धे प्राणांस्त्यक्त्वा धनानि च प्राणांस्त्यक्त्वा धनानि च प्राणांस्त्यक्त्वा धनानि च आचार्याः पितरः पुत्रास् आचार्याः पितरः पुत्रास् आचार्याः पितरः पुत्रास् तथैव च पितामहः तथैव च पितामहः तथैव च पितामहः मातुलाः श्वशुराः पौत्राः मातुलाः श्वशुराः पौत्राः मातुलाः श्वशुराः पौत्राः श्यालाः सम्बन्धिनस्तथा श्यालाः सम्बन्धिनस्तथा श्याला सम्बन्धिनस्तथा एतान्नहन्तुमिच्छामि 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 घ्नतोऽपि मधुसूदन घ्नतोऽपि मधुसूदन घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य अपि त्रैलोक्यराज्यस्य अपि त्रैलोक्यराज्यस्य हेतोः किं नो महि कृते हेतोः किं नो महि कृते हेतो किं नो महि कृते निहत्य धार्तराष्ट्रान्नः निहत्य धार्तराष्ट्रान्नः निहत्य धार्तराष्ट्रान्नः का प्रीति स्यात् जनार्दन का प्रीति स्यात् जनार्दन का प्रीति स्यात् जनार्दन पापमेवाश्रयेदस्मान् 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 अद्वैताना ततायिनः अद्वैताना ततायिनः अद्वैतानाततायिनः तस्मान्नार्हा वयं हन्तुम् तस्मान्नार्हा वयं हन्तुम् तस्मान्नार्हा वयं हन्तुम् धार्तराष्ट्रान् सबान्धवान् धार्तराष्ट्रान् सबान्धवान् धार्तराष्ट्रान् सबान्धवान् स्वजनम् हि कथम् हत्वा स्वजनम् हि कथम् हत्वा स्वजनम् हि कथम् हत्वा सुखिनः श्याम माधव सुखिनः श्याम माधव सुखिनः श्याम माधवः यद्यप्येतेन पश्यन्ति यद्यप्येतेन पश्यन्ति यद्यप्येतेन पश्यन्ति लोभोपहत चेतसः लोभोपहत चेतसः लोभोपहत चेतसः कुलक्षय कृतम् दोषम् कुलक्षय कृतम् दोषम् कुलक्षय कृतम् दोषम् मित्रद्रोहे च पातकम् मित्रद्रोहे च पातकम् मित्रद्रोहे च पातकम् कथम् न ज्ञेयमस्माभिः कथम् न ज्ञेयमस्माभिः कथम् न ज्ञेयमस्माभिः पापादस्मान्निवर्तितुम् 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 कुलक्षय कृतम् दोषम् कुलक्षय कृतम् दोषम् कुलक्षय कृतम् दोषम् प्रपश्यद्भिर्जनार्दन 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 कुलक्षये प्रणश्यन्ति कुलक्षये प्रणश्यन्ति कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः कुलधर्माः सनातनाः कुलधर्माः सनातनाः धर्मे नष्टे कुलम् कृत्स्नम् धर्मे नष्टे कुलम् कृत्स्नम् धर्मे नष्टे कुलम् कृत्स्नम् अधर्मोऽभिभवत्युत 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 अधर्माभिभवात् कृष्ण अधर्माभिभवात् कृष्ण अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः प्रदुष्यन्ति कुलस्त्रियः प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेया स्त्रीषु दुष्टासु वार्ष्णेया स्त्रीषु दुष्टासु वार्ष्णेया जायते वर्णसङ्करः जायते वर्णसङ्करः जायते वर्णसङ्करः सङ्करो नरकायैव सङ्करो नरकायैव सङ्करो नरकायैव कुलघ्नानां कुलस्य च कुलघ्नानां कुलस्य च कुलघ्नानां कुलस्य च पतन्ति पितरो येषाम् पतन्ति पितरो येषाम् पतन्ति पितरो येषाम् लुप्तपिण्डोदकक्रियाः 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 दोषैरेतैः कुलघ्नानां दोषैरेतैः कुलघ्नानां दोषैरेतैः कुलघ्नानां वर्णसङ्करकारकैः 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 उत्साद्यन्ते जातिधर्माः उत्साद्यन्ते जातिधर्माः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः कुलधर्माश्च शाश्वताः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणाम् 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 मनुष्याणाम् जनार्दन मनुष्याणाम् जनार्दन मनुष्याणाम् जनार्दन नरके नियतम् वासो नरके नियतम् वासो नरके नियतम् वासो भवतीत्यनुशुश्रुमा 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 अहोबतमहत्पापम् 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 कर्तुम् व्यवसिता वयम् कर्तुम् व्यवसिता वयम्
कर्तुं व्यवसिता वयम् यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः यदि माम प्रतीकारम् अशस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणेहन्युस् तन्मे क्षेमतरं भवेत् सञ्जय उवाच एवमुक्त्वार्जुनसङ्ख्ये रथोपस्थ उपाविशत् विसृज्य सशरं चापम् शोकसंविघ्नमानसः हरे कृष्णा कृष्ण कृष्णा हरे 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 रामा राम राम हरे हरे।